प्रणम्य शिरसा ब्रह्मयोनिं सरस्वतीं। वच्चार्थवत्पदं तत्सर्वं त्वय्य संयोगं योगवद्देवि संस्थितम्। त्वमक्षरं परं देवी यत्र सर्वं प्रतिष्ठितम्। अक्षरं परमं देवी संस्थितं परमाणुवत्। अक्षरं परमं ब्रह्म विश्वं चैतत्क्षरात्मकम्। दारुण्यवस्थितो बह्निः भौमाश्च परमाणवः। तथा त्वयि स्थितं ब्रह्म जगच्छेदम् अशेषतः। ओंकाराक्षर संस्थानम् यत्तु देवि स्थिरास्थिरम्। तत्र मात्रात्रयं सर्वम् अस्ति यद्देवि नास्ति च। त्रयो लोकास्त्रयो वेदाः त्रैविध्यं पावकत्रयम्। त्रिणी ज्योतींषिवर्णाश्च त्रयो धर्मागमस्तथा। त्रयो गुणस्त्रयः शब्दः त्रयो वेदस्तथाश्रमाः। त्रयः कालास्तथावस्थाः पितरो हर्निषादयः। एतन्मात्रा त्रयम् तव रूपं सरस्वती। विभिन्न दर्शिनाम् आद्या ब्रह्मणो हि सनातनः। सोम संस्थाः विस्संस्थाः पाक संस्थाश्च सप्तयाः। तास्त्वदुच्चारणात् देवी क्रियन्ते ब्रह्मवादिभिः। अनिर्देश्यं तथा चान्यद् अर्थमात्रान्वितं परम्। कार्यक्षयं दिव्यं परिणाम विवर्जितं। तवैतत्परमं रूपं यन्न शक्यं मयोदितुम्। न चास्येन चतः जिह्वा ताम्रोष्टादिभिरुच्यते।
दृश्यते इन्द्रोपीवसवो ब्रह्मा चंद्रार्कौ ज्योतिरेव च परमेश्वरं सांख्य वेदांत वादोक्तं बहुशाकास्तिरीकृतं अनादि मध्य निधनं सदसन्न सदेवयत् एकंत्वनेकं नाप्येकं भवभेद समाश्रितं अनाख्यं षड्गुणाख्यं च वर्गाख्यं त्रैगुणाश्रयं नानाशक्तिमतामेकं शक्तिवैभाविकं परम् सुखासुखं महासौख्य रूपं त्वयि विभाव्यते एवं देवी त्वया व्याप्तं सकलं निष्कलं च यत् येर्था नित्ये ये विनश्यन्ति चान्ये स्थूला ये च सूक्ष्माति सूक्ष्माः एवा भूमौ येन्तरिक्षेण्यतो वा तेषां तेषां त्वत्त एवापलो समस्तम् यद्वा भूतेष्वेकमेकञ्च किञ्चित् यद्दिव्यस्ति क्षमातलेखेऽन्यतो वा त्वं सद्भद्रं त्वत्स्वरैर्व्यञ्जनैश्च सरस्वतीस्तवं संपूर्णम्। प्रणम्य शिरसा ब्रह्मयोनिं सरस्वती सदसद्देवि सत्किञ्चिन् मोक्षवच्चार्थवत्पदम् सर्वं त्वय्य संयोगं योगवद्देवि संस्थितम् ओ
सर्वं प्रतिष्ठितं अक्षरं परमं देवी संस्थितं परमाणुवत् चैतत्क्षरात्मकं दारुण्यवस्थितो बह्निः भौमाश्च परमाणवः तथा त्वयि स्थितं ब्रह्म जगच्छेदम् अशेषतः ओंकाराक्षर संस्थानं यत्तु देवी स्थिरास्थिरम् तत्र मात्रात्रयं सर्वं अस्ति यद्देवी नास्ति च त्रयो लोकास्त्रयो वेदाः त्रैविध्यं पावकत्रयम् त्रिणी ज्योतींषिवर्णाश्च त्रयो धर्मागमस्तथा त्रयो गुणस्त्रयः शब्दः त्रयो वेदस्थताश्रमाः त्रयः कालास्तथावस्थाः पितरो हर्निषादयः एतन्मात्रात्रयम् तव रूपं सरस्वती विभिन्नदर्शिणाम् आद्या ब्रह्मणो हि सनातनः सोमसंस्थाः विस्संस्थाः पाकसंस्थाश्च तास्त्वदुच्चारणाद्देवी क्रियन्ते ब्रह्मवादिभिः अनिर्देश्यं तथा चान्यद् अर्थमात्रान्वितं परम् परमं रूपं यन्न शक्यं मयोदितुम् न चास्येन चतः जिह्वा ताम्रोष्टादिभिरुच्यते इन्द्रोऽपी वसवो ब्रह्मा चन्द्रार्कौ ज्योतिरेव च विश्वावासं विश्वरूपं विश्वेशं परमेश्वरं सांख्यवेदान्तवादोक्तं बहुशाखास्थिरीकृतम् अनादि मध्य निधनम्
प्रसन्न सदेवयत् एकं त्वनेकं नाप्येकं भवभेद समाश्रितम् अनाख्यं षड्गुणाख्यं च वर्गाख्यं त्रैगुणाश्रयम् नानाशक्तिमतामेकं शक्तिवैभाविकं परम् सुखासुखं महासौख्य रूपं त्वयि विभाव्यते एवं देवी त्वया व्याप्तं सकलं निष्कलं च यत् येर्था नित्ये ये विनश्यन्ति चान्ये स्थूला ये च सूक्ष्मातिसूक्ष्माः एवा भूमौ येऽन्तरिक्षेऽन्यतो वा तेषां त्वत्त एवापलोभिः मूर्तं समस्तं यद्वा भूतेष्वेकमेकञ्च किञ्चित् यद्दिव्यस्ति क्षमातलेखेऽन्यतो वा त्वं सद्भद्रं त्वत्स्वरैर्व्यञ्जनैश्च सरस्वतीस्तवं संपूर्णम्। जगद्धात्रीमहं देवीं आरिराधयि शुशुभां ोष्ये प्रणम्य शिरसा ब्रह्मयोनिं सरस्वतीम् सदा सद्देवि सत्किञ्चिन् मोक्षवच्चार्थवत्पदम् सर्वं त्वय्य संयोगं योगवद्देवि संस्थितम् त्वमक्षरं परं देवी यत्र सर्वं प्रतिष्ठितम् अक्षरं परमं देवी संस्थितं परमाणुवत् अक्षरं परमं ब्रह्म विश्वं चैतत्क्षरात्मकम् अवस्थितो बह्निः भौमाश्च परमाणवः तथा त्वयि स्थितं ब्रह्म जगत्
छेदम अशेषतः ओंकाराक्षर संस्थानम् यत्तु देवी स्थिरास्थिरम् त्रयो लोकास्त्रयो वेदाः त्रैविध्यं पावकत्रयम् त्रिणी ज्योतींषि वर्णाश्च त्रयो धर्मागमस्तथा त्रयो गुणस्त्रयः शब्दः त्रयो वेदस्तथाश्रमाः त्रयः कालास्तथावस्थाः पितरो हर्निषादयः एतन्मात्रा त्रयम् तव रूपं सरस्वती विभिन्न दर्शिनाम् आद्या ब्रह्मणो हि सनातनः सोम संस्थाः विस्संस्थाः पाक संस्थाश्च तास्त्वदुच्चारणाद्देवी क्रियन्ते ब्रह्मवादिभिः अनिर्देश्यं तथा चान्यद् अर्थमात्रान्वितं परम् परमं रूपं यन्न शक्यं मयोदितुम् न चास्येन च तः जिह्वा ताम्रोष्टादिभिरुच्यते इन्द्रोपीवसवो ब्रह्मा चन्द्रार्कौ ज्योतिरेव च विश्वावासं विश्वरूपं विश्वेशं परमेश्वरं सांख्यवेदान्तवादोक्तं बहुशाखास्थिरीकृतम् सन्न सदेव यत् एकं त्वनेकं नाप्येकं भवभेदसमाश्रितम् अनाख्यं षड्गुणाख्यं च वर्गाख्यं त्रैगुणाश्रयम् नानाशक्तिमतामेकं शक्तिवैभाविकं परम् सुखासुखं महासौख्यम्
प्राप्य रूपं त्वयि विभाव्यते एवं देवि त्वया व्याप्तं सकलं निष्कलं च यत् नश्यन्ति चान्ये एवा स्थूला ये च सूक्ष्मातिसूक्ष्माः एवा भूमौ येऽन्तरिक्षेऽन्यतो वा तेषां तेषां त्वत्त एवापलो समस्तम् यद्वा भूतेष्वेकमेकञ्च किञ्चित् यद्दिव्यस्ति क्षमातलेखेऽन्यतो वा त्वं सद्भद्रं त्वत्स्वरैर्व्यञ्जनैश्च सरस्वतीस्तवं संपूर्णम्। प्रणम्य शिरसा ब्रह्मयोनिं सरस्वती सदसद्देवि सत्किञ्चिन् मोक्षवच्चार्थवत्पदम् सर्वं त्वय्य संयोगं योगवद्देवि संस्थितम् त्वमक्षरं परं देवि यत्र सर्वं प्रतिष्ठितम् अक्षरं परमं देवी संस्थितं परमाणुवत् अक्षरं परमं ब्रह्म विश्वं चैतत्क्षरात्मकम् अवस्थितो बह्निः भौमाश्च परमाणवः तथा त्वयि स्थितं ब्रह्म जगच्छेदम् अशेषतः ओङ्काराक्षरसंस्थानम् देवि स्थिरा स्थिरम् तत्र मात्रात्रयं सर्वम् अस्ति यद्देवि नास्ति च त्रयो लोकास्त्रयो वेदाः त्रैविध्यं पावकत्रयम्
धर्माश्च त्रयो धर्मागमस्तथा त्रयो गुणस्त्रयः शब्दः त्रयो वेदस्तथाश्रमाः पितरो हर्निषादयः एतन्मात्रा त्रयं देवी तव रूपं सरस्वती संस्थाः विस्संस्थाः पाकसंस्थाश्च सप्तयाः तास्त्वदुच्चारणाद्देवी क्रियन्ते ब्रह्मवादिभिः अनिर्देश्यं तथा चान्यद् मात्रान्वितं परम् अविकार्यक्षयं दिव्यं परिणाम विवर्जितं तवैतत्परमं रूपं यन्न शक्यं मयोदितुम् चास्येन च तः जिह्वा ताम्रोष्टादिभिरुच्यते इन्द्रोऽपी वसवो ब्रह्मा चन्द्रार्कौ ज्योतिरेव च परमेश्वरं सांख्यवेदान्तवादोक्तं बहुशाखास्थिरीकृतम् अनादिमध्यनिधनं सदसन्न सदेवयत् कन्त्वनेकं नाप्येकं भवभेदसमाश्रितम् अनाख्यं षड्गुणाख्यं च वर्गाख्यं त्रैगुणाश्रयम् शक्तिमतामेकं शक्तिवैभाविकं परम् सुखासुखं महासौख्य रूपं त्वयि विभाव्यते एवं देवि त्वया व्याप्तं सकलं निष्कलं च यत् येर्था नित्ये ये विनश्यन्ति चान्ये एवा स्थूला ये च सूक्ष्माति सूक्ष्माः एवा भूमौ येऽन्तरिक्षेऽन्यतो वा तेषां तेषां त्वत्त एवापलोभिः
मूर्तं समस्तं यद्वा भूतेष्वेकमेकं च किञ्चित् यद्दिव्यस्ति क्षमातलेखेऽन्यतो वा त्वं सद्भद्रं त्वत्स्वरैर्व्यञ्जनैश्च सरस्वती स्तवम्।